रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्यातरण्या विज्ञानैः उद्धरास्मानतः स्वयं स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भव कर्मणि सन्धि विश्वेश विधयो हि विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोको यमीप्सितः तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नौ भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्यातरण्या विज्ञानैः उद्धरास्मानतः स्वयं स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भव कर्मणि सन्धि विश्वेश विधयो हि विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोको यमीप्सितः तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नौ भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे। भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे। अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले। रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये। यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्यातरण्या विज्ञानैः उद्धरास्मानतः स्वयं। स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भवकर्मणि। सन्धि विश्वेशविधयो हि विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः। तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु। त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय। ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नौ भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे। भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले। रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये। यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्यातरण्या विज्ञानैः उद्धरास्मानतः स्वयं। स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भवकर्मणि। सन्धि विश्वेशविधयो हि विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः। तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु। त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय। ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नौ भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे। भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे। जन्मोर्मिसङ्गसहिते योषिण्णक्रोधसङ्कुले रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्या विज्ञानैः उद्धरास्मानतः स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भव कर्मणि सन्धि विश्वेश विधयो हे विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोको यमीप्सितः तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नो भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिण्णक्रोधसङ्कुले रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्या विज्ञानैः उद्धरास्मानतः स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भव कर्मणि सन्धि विश्वेश विधयो हे विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोको यमीप्सितः तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नो भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिण्णक्रोधसङ्कुले रतिस्रोतसमायुक्ते गम्भीरे घोर एव च। प्रथमामृतरूपे च परिणामविशालये यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्या विज्ञानैः उद्धरास्मानतः स्वयं स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भव कर्मणि सन्धि विश्वेश विधयो हि विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोको यमीप्सितः तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नो भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्या विज्ञानैः उद्धरास्मानतः स्वयं स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भव कर्मणि सन्धि विश्वेश विधयो हि विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोको यमीप्सितः तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नो भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ। बुद्ध्या तरण्या विज्ञानैः उद्धरास्मानतः स्वयं। स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भव कर्मणि। सन्धि विश्वेश विधयो हि विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः। तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु। त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय। ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नौ भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्या तरण्या विज्ञानैः उद्धरास्मानतः स्वयं। स्वयं च त्वं कर्णधार प्रसीद मधुसूदन मद्विधा कतिचिन्नाथ नियोज्या भव कर्मणि। सन्धि विश्वेश विधयो हि विश्वेश्वर माधव न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः। तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु। त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय। ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नौ भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले रतिस्रोतसमायुक्ते गम्भीरे घोर एव च प्रथमामृतरूपे च परिणामविशालये यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ बुद्ध्या तरण्या विज्ञानैः उद्धरास्मानतः स्वयं। स्वयं च त्वं कर्णधार प्रसीद मधुसूदन। मद्विधा कतिचिन्नाथ नियोज्या भवकर्मणि। सन्धि विश्वेशविधयो हि विश्वेश्वर माधव। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः। तथापि च स्पृहा कामे तद्भक्तिव्यवधायके। हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु। त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय। ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नौ भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे। दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे। भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे। अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे। जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले। रतिस्रोतसमायुक्ते गम्भीरे घोर एव च। प्रथमामृतरूपे च परिणामविशालये। यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ। बुद्ध्यातरण्या विज्ञानैः उद्धरास्मानतः स्वयं। स्वयं च त्वं कर्णधार प्रसीद मधुसूदन। मद्विधा कतिचिन्नाथ नियोज्या भवकर्मणि। सन्धि विश्वेशविधयो हि विश्वेश्वर माधव। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः। तथापि च स्पृहा कामे तद्भक्तिव्यवधायके। हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु। त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय। ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नौ भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः। रक्ष रक्ष हरे मां च निमग्नं कामसागरे। दुष्कीर्तिजलपूर्णे च दुष्पारे बहुसङ्कटे। भक्तिविस्मृतिबीजे च विपत्सोपानदुस्तरे। अतीव निर्मलज्ञान चक्षुप्रच्छन्नकारणे। जन्मोर्मिसङ्गसहिते योषिन्न क्रोधसङ्कुले। रतिस्रोतसमायुक्ते गम्भीरे घोर एव च। प्रथमामृतरूपे च परिणामविशालये। यमालयप्रवेशाय मुक्तिद्वारादिविस्मृतौ। बुद्ध्यातरण्या विज्ञानैः उद्धरास्मानतः स्वयं। स्वयं च त्वं कर्णधार प्रसीद मधुसूदन। मद्विधा कतिचिन्नाथ नियोज्या भवकर्मणि। सन्धि विश्वेशविधयो हि विश्वेश्वर माधव। न कर्मक्षेत्रमेवेदं ब्रह्मलोकोऽयमीप्सितः। तथापि च स्पृहा कामे तद्भक्तिव्यवधायके हे नाथ करुणासिन्धो दीनबन्धो कृपां कुरु। त्वं महेश महाज्ञाता दुष्स्वप्नं मां न दर्शय। ब्रह्मणा निर्मितं स्तोत्रं भक्तियुक्तिश्च यः पठेत् स चैवाकर्मविषये न निमग्नो भवेद्ध्रुवम्। ॐ हरये नमः। ॐ केशवाय नमः। ॐ पद्मनाभाय नमः। ॐ वामनाय नमः। ॐ वेदगर्भाय नमः। ॐ मधुसूदनाय नमः। ॐ वासुदेवाय नमः। ॐ वाराह्यै नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ जनार्दनाय नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीधराय नमः।